ओम गणेशाय नमः। ओम सीतायै नमः। ओम रामाय नमः। प्रहेलिका प्रारम्भं कुर्मः। एकं पत्रं लेखनीं च स्वीकरोतु। प्राप्ताङ्कस्य गणनां करोतु। अन्ते कमेण्ट् बाक्स् मध्ये स्थापयतु। श्रीरामस्य पितुः नाम किम्? श्रीरामस्य पितुः नाम किम्? श्रीरामस्य मातुः नाम किम्? श्रीरामस्य मातुः नाम किम्? रामजन्मतिथिः का? पंचमी, नवमी, पूर्णिमा। रामजन्मतिथिः का? पंचमी, नवमी, पूर्णिमा। श्रीराम जन्मस्थानं किम्? श्रीराम जन्मस्थानं किम्? श्रीरामः कस्य देवतायाः अवतारः अस्ति? श्रीरामः कस्य देवतायाः अवतारः अस्ति? दशरथस्य कति पत्न्याः सन्ति? दशरथस्य कति पत्न्याः सन्ति? दशरथस्य त्रयाणां पत्नीनां नामानि वदतु। दशरथस्य त्रयाणां पत्नीनां नामानि वदतु। दशरथस्य कति पुत्राः सन्ति? दशरथस्य कति पुत्राः सन्ति? दशरथस्य पुत्राणां नामानि वदतु। दशरथस्य पुत्राणां नामानि वदतु। लक्ष्मणस्य माता का? लक्ष्मणस्य माता का? कैकेय्याः पुत्रस्य नाम किम्? कैकेय्याः पुत्रस्य नाम किम्? रामलक्ष्मणश्च केन सह यज्ञरक्षणार्थं गतवान्? रामलक्ष्मणश्च केन सह यज्ञरक्षणार्थं गतवान्? श्रीरामः एका शिलारूपेण स्त्रियाः उद्धारं कृतवान्। तस्याः नाम किम्? श्रीरामः एका शिलारूपेण स्त्रियाः उद्धारं कृतवान्। तस्याः नाम किम्? अहिल्या कस्य मुनेः पत्नी आसीत्? अहिल्या कस्य मुनेः पत्नी आसीत्? जनकपुरी देशस्य राजा कः? जनकपुरी देशस्य राजा कः? सीतायाः मातुः नाम किम्? सीतायाः मातुः नाम किम्? श्रीराम सीतायाः सर्वप्रथमं मेलनं कुत्र अभवत्? पुष्पवाटिकायां, मन्दिरे
अथवा स्वयंवरस्थले। श्रीरामसीतायाः सर्वप्रथमं मेलनं कुत्र अभवत्? पुष्पवाटिकायां, मन्दिरे अथवा स्वयंवरस्थले। जनकपुर्यां कस्याः स्वयंवरम् आसीत्? जनकपुर्यां कस्याः स्वयंवरम् आसीत्? स्वयंवरे श्रीरामः कस्य धनुं भङ्गं कृतवान्? स्वयंवरे श्रीरामः कस्य धनुं भङ्गं कृतवान्? श्रीरामः शिवधनुं भङ्गं कृतवान्। तस्य धनोः नाम किम्? श्रीरामः शिवधनुं भङ्गं कृतवान्। तस्य धनोः नाम किम्? शिवधनुः भङ्गम् अभवत् इति ज्ञात्वा कः रामाय अक्रुध्यत? शिवधनुः भङ्गम् अभवत् इति ज्ञात्वा कः रामाय अक्रुध्यत? लक्ष्मणस्य विवाहः कया सह अभवत्? लक्ष्मणस्य विवाहः कया सह अभवत्? भरतस्य पत्न्याः नाम किम्? भरतस्य पत्न्याः नाम किम्? श्रुतकीर्ति कस्य पत्नी आसीत्? श्रुतकीर्ति कस्य पत्नी आसीत्? कैकेय्याः सेविकायाः नाम किम्? कैकेय्याः सेविकायाः नाम किम्? का वरं प्रष्टुं कोपभवने गतवती? का वरं प्रष्टुं कोपभवने गतवती? कैकेयी राजा दशरथं वरं पृष्टवती। कति वराः पृष्टवती? कैकेयी राजा दशरथं कति वराः पृष्टवती? कैकेयी कम् अयोध्यायाः राजा भवितुम् इच्छति स्म? कैकेयी कम् अयोध्यायाः राजा भवितुम् इच्छति स्म? श्रीराम सीता कति वर्षाणि पर्यन्तं वने उषितवान्? श्रीराम सीता कति वर्षाणि पर्यन्तं वने उषितवान्? श्रीरामस्य वनं गमनं समये भरतः अयोध्यायां न आसीत्। सः कुत्र आसीत्? श्रीरामस्य वनं गमनं समये भरतः अयोध्यायां न आसीत्। सः कुत्र आसीत्? रामेण सह एकः अनुजः अपि वनं गतवान्। तस्य नाम किम्? रामेण सह एकः अनुजः अपि वनं गतवान्। तस्य नाम किम्? राम सीता लक्ष्मणः
वनं प्रति रथेन गतवान्। रथं कः चालितवान्? राम सीता लक्ष्मणः वनं प्रति रथेन गतवान्। रथं कः चालितवान्? निषादराजः कस्य पुरस्य राजा आसीत्? निषादराजः कस्य पुरस्य राजा आसीत्? श्रीरामः शृङ्गवेरपुरतः नदीपारं गतवान्। नद्याः नाम किम्? श्रीरामः शृङ्गवेरपुरतः नदीपारं गतवान्। नद्याः नाम किम्? गङ्गापारं कर्तुं समये नौकायाः केवटः कः? गङ्गापारं कर्तुं समये नौकायाः केवटः कः? केवटस्य नाम वदतु। नौकायाम् उपवेष्टुं पूर्वं केवटः श्रीरामस्य कम् अङ्गं प्रक्षालितवान्? नौकायाम् उपवेष्टुं पूर्वं केवटः श्रीरामस्य कम् अङ्गं प्रक्षालितवान्? नदीपारं कृत्वा श्रीरामः केवटाय किं दातुम् इष्टवान्? नदीपारं कृत्वा श्रीरामः केवटाय किं दातुम् इष्टवान्? वनवाससमये श्रीरामः भरतं कुत्र मिलितवान्? वनवाससमये श्रीरामः भरतं कुत्र मिलितवान्? वने श्रीरामः भरतं सिंहासने स्थापयितुं किं दत्तवान्? वने श्रीरामः भरतं सिंहासने स्थापयितुं किं दत्तवान्? यावत् पर्यन्तं श्रीरामः वने वसन् आसीत् तावत् पर्यन्तं भरतः कुत्र अवसत्? यावत् पर्यन्तं श्रीरामः वने वसन् आसीत् तावत् पर्यन्तं भरतः कुत्र अवसत्? कः कागस्य भेषं धरित्वा सीतायाः पादं चञ्चुप्रहारं कृतवान्? कः कागस्य भेषं धरित्वा सीतायाः पादं चञ्चुप्रहारं कृतवान्? प्रतिकाररूपेण श्रीरामः जयन्तस्य किम् अङ्गं भङ्गं कृतवान्? प्रतिकाररूपेण श्रीरामः जयन्तस्य किम् अङ्गं भङ्गं कृतवान्? जयन्तः कस्य पुत्रः? जयन्तः कस्य पुत्रः? वने का सीतायै
दिव्यवस्त्राणि दिव्य आभूषणानि दत्तवती। वने का सीतायै दिव्यवस्त्राणि दिव्य आभूषणानि दत्तवती। लक्ष्मणः कस्य नासिका कर्तितवान्? लक्ष्मणः कस्य नासिका कर्तितवान्? शूर्पणखायाः वास्तविक नाम का? शूर्पणखायाः वास्तविक नाम का? शूर्पणखया सह द्वौ दैत्यौ रामलक्ष्मणेन सह युद्धं कर्तुम् आगतवन्तौ। तयोः नामनी किम्? शूर्पणखया सह द्वौ दैत्यौ रामलक्ष्मणेन सह युद्धं कर्तुम् आगतवन्तौ। तयोः नामनी किम्? सीताहरण कर्तुं रावणः कस्य सहायं पृष्टवान्? सीताहरण कर्तुं रावणः कस्य सहायं पृष्टवान्? मारीचः कस्य भेषं धारितवान्? मारीचः कस्य भेषं धारितवान्? रावणः केन मार्गेण सीतां नीतवान्? जलेन, आकाशेन, थलेन। रावणः केन मार्गेण सीतां नीतवान्? जलेन, आकाशेन, थलेन। रावणः सीतां दक्षिणदिशं प्रति नीतवान् इति सूचनां कः श्रीरामं दत्तवान्? रावणः सीतां दक्षिणदिशं प्रति नीतवान् इति सूचनां कः श्रीरामं दत्तवान्? स्वयं फलानि खादित्वा का रामाय खादितुं दत्तवती? स्वयं फलानि खादित्वा का रामाय खादितुं दत्तवती? शबरी श्रीरामलक्ष्मणं च कस्मिन् वने मिलितवती? शबरी श्रीरामलक्ष्मणं च कस्मिन् वने मिलितवती? वनस्य नाम वदतु। शबर्याः गुरुः एकः मुनिः आसीत्। गुरोः नाम किम्? शबर्याः गुरुः एकः मुनिः आसीत्। गुरोः नाम किम्? रामः शबरीं भक्ति उपदेशं कृतवान्। भक्त्याः नाम किम्? रामः शबरीं भक्ति उपदेशं कृतवान्। भक्त्याः नाम किम्? कः रामसुग्रीवयोः मेलयितवान्? कः रामसुग्रीवयोः मेलयितवान्?
हनुमान् कः? कपिः मूषकः भल्लूकः। हनुमान् कः? कपिः मूषकः भल्लूकः। श्रीरामः सुग्रीवस्य कृते कस्य वधं कर्तुं प्रतिज्ञां कृतवान्? श्रीरामः सुग्रीवस्य कृते कस्य वधं कर्तुं प्रतिज्ञां कृतवान्? बाल्याः पत्न्याः नाम किम्? बाल्याः पत्न्याः नाम किम्? सुग्रीवः कस्य देशस्य राजा अभवत्? सुग्रीवः कस्य देशस्य राजा अभवत्? किष्किन्धायाः युवराजः कः? किष्किन्धायाः युवराजः कः? तटे आगत्य विशालसमुद्रं दृष्ट्वा वानराः दुःखम् अनुभूतवन्तः। सीता अन्वेषयितुं समुद्रलङ्घनं करोतु। कः एवम् उपायम् उक्तवान्? सीता अन्वेषयितुं समुद्रलङ्घनं करोतु। कः उक्तवान्? सम्पाति कस्य भ्राता आसीत्? सम्पाति कस्य भ्राता आसीत्? कः समुद्रलङ्घनम् अकरोत्? कः समुद्रलङ्घनम् अकरोत्? कः हनुमन्तं तस्य बलं स्मारितवान्? कः हनुमन्तं तस्य बलं स्मारितवान्? समुद्रलङ्घनं समये हनुमान् कस्य राक्षस्याः मुखे प्रविष्टवान्? समुद्रलङ्घनं समये हनुमान् कस्य राक्षस्याः मुखे प्रविष्टवान्? लङ्कायाः द्वारे एका राक्षसी हनुमतः मार्गम् अवरोधितवती। तस्याः नाम किम्? लङ्कायाः द्वारे एका राक्षसी हनुमतः मार्गम् अवरोधितवती। तस्याः नाम किम्? हनुमान् लङ्कनीं कथं प्रहारितवान्? हनुमान् लङ्कनीं कथं प्रहारितवान्? मुष्टिकया, गदया, पादेन। लङ्कायाम् एकः राक्षसः रामनामं जपितवान्। सः कः? लङ्कायाम् एकः राक्षसः रामनामं जपितवान्। सः कः? रावणः माता सीतां कुत्र स्थापितवान्? वाटिकायाः नाम किम्? रावणः माता सीतां कुत्र स्थापितवान्? वाटिकायाः नाम वदतु। अशोकवाटिकायां माता सीता दुःखेन एकां राक्षसीं चिता निर्मायितुं
प्रार्थितवती। राक्षस्याः नाम किम्? अशोकवाटिकायां माता सीता दुःखेन एकां राक्षसीं चिता निर्मायतुं प्रार्थितवती। राक्षस्याः नाम किम्? हनुमान् सीतां रामस्य किं चिह्नं प्रदर्शितवान्? हनुमान् सीतां रामस्य किं चिह्नं प्रदर्शितवान्? अशोकवाटिकायां हनुमान् रावणस्य एकं पुत्रं मारितवान्। नाम किम्? अशोकवाटिकायां हनुमान् रावणस्य एकं पुत्रं मारितवान्। तस्य नाम किम्? कः हनुमन्तं मेघपाशेन बद्धित्वा रावणस्य सभायां नीतवान्? कः हनुमन्तं मेघपाशेन बद्धित्वा रावणस्य सभायां नीतवान्? कः लङ्कादहनं कृतवान्? कः लङ्कादहनं कृतवान्? हनुमान् स्वस्य कस्य अङ्गस्य प्रयोगं कृत्वा लङ्कादहनं कृतवान्? हनुमान् स्वस्य कस्य अङ्गस्य प्रयोगं कृत्वा लङ्कादहनं कृतवान्? लङ्कात् प्रत्यागमनं समये माता सीता हनुमन्तं कम् आभूषणं दत्तवती? लङ्कात् प्रत्यागमनं समये माता सीता हनुमन्तं कम् आभूषणं दत्तवती? रावणस्य पत्न्याः नाम किम्? रावणस्य पत्न्याः नाम किम्? रावणः सभायाम् अनुजस्य अपमानं कृतवान्। अनुजस्य नाम किम्? रावणः सभायाम् अनुजस्य अपमानं कृतवान्। अनुजस्य नाम किम्? विभीषणस्य वचनं नीतिपूर्णः इति रावणस्य सभायां कः उक्तवान्? विभीषणस्य वचनं नीतिपूर्णः इति रावणस्य सभायां कः उक्तवान्? द्वौ भ्रातरौ रामसेतुनिर्माणं कृतवान्। तयोः नामनि वदतु। द्वौ भ्रातरौ रामसेतुनिर्माणं कृतवान्। तयोः नामनि वदतु। समुद्रपारं कृत्वा लङ्काम् आगत्य श्रीरामः कस्मिन् पर्वते वसति स्म? समुद्रपारं कृत्वा लङ्काम् आगत्य श्रीरामः कस्मिन् पर्वते वसति स्म? रावणस्य सभायां श्रीरामः एकं शान्तिदूतं प्रेषितवान्। तस्य पादं कोऽपि लेशमात्रम् अपि विचलितकर्तुं न शक्तवान्। सः कः? रावणस्य सभायां कस्य पादं कोऽपि लेशमात्रमपि विचलितकर्तुं न शक्तवान्?
युद्धे कः लक्ष्मणं मूर्छितं कृतवान्? युद्धे कः लक्ष्मणं मूर्छितं कृतवान्? यदा लक्ष्मणः मूर्छितः अभवत् तदा हनुमान् लङ्कातः एकं वैद्यम् आनीतवान्। वैद्यस्य नाम किम्? यदा लक्ष्मणः मूर्छितः अभवत् तदा हनुमान् लङ्कातः एकं वैद्यम् आनीतवान्। वैद्यस्य नाम किम्? यः बूटी लक्ष्मणं पुनर्जीवनं दत्तवती तस्याः बूट्याः नाम किम्? या बूटी लक्ष्मणं पुनर्जीवनं दत्तवती तस्याः बूट्याः नाम किम्? सञ्जीविनी बूटीम् आनेतुं समये कः राक्षसः मुनिवेषं धारयित्वा हनुमन्तम् अवरोधितुम् इष्टवान्? सञ्जीविनी बूटीम् आनेतुं समये कः राक्षसः मुनिवेषं धारयित्वा हनुमन्तम् अवरोधितुम् इष्टवान्? सः मुनिः न कालनेमी राक्षसः इति कः पशुः हनुमन्तम् उक्तवान्? सः मुनिः न कालनेमी राक्षसः इति कः पशुः हनुमन्तम् उक्तवान्? कः षट्मासपर्यन्तं निद्रां करोति स्म? कः षट्मासपर्यन्तं निद्रां करोति स्म? कः रावणस्य वधं कृतवान्? कः रावणस्य वधं कृतवान्? रावणं मारितुं रामः रावणस्य कम् अङ्गं लक्षितवान्? रावणं मारितुं रामः रावणस्य कम् अङ्गं लक्षितवान्? श्रीराम सीताश्च विमानेन अयोध्यां प्रत्यागतवन्तौ। विमानस्य नाम किम्? श्रीराम सीताश्च विमानेन अयोध्यां प्रत्यागतवन्तौ। विमानस्य नाम किम्? रावणः कस्मात् पुष्पकविमानं गृहीतवान्? रावणः कस्मात् पुष्पकविमानं गृहीतवान्? श्रीरामस्य कति पुत्राः आसन्? श्रीरामस्य कति पुत्राः आसन्? श्रीरामसीतयोः पुत्रयोः नामनि वदतु। श्रीरामसीतयोः पुत्रयोः नामनि वदतु। लवकुशस्य जन्म कस्य आश्रमे अभवत्? लवकुशस्य जन्म कस्य आश्रमे अभवत्? अयोध्यानगरी कस्याः नद्याः तटे अस्ति? अयोध्यानगरी कस्याः नद्याः तटे अस्ति? नद्याः नाम किम्?
युगचतुष्टयम् अस्ति। द्वापरयुग, त्रेतायुग, कलयुग, सतयुग। श्रीराम अवतारं कदा अभवत्? श्रीराम अवतारं कस्मिन् युगे अभवत्? रामायणं कः लिखितवान्? रामायणं कः लिखितवान्? रामायणं कस्यां भाषायाम् अस्ति? रामायणं कस्यां भाषायाम् अस्ति? नमो नमः।